अभिवादये अहमस्मि नारायणदत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी पञ्चदेशानाम् ऐतिहासिकयात्रां सम्पाद्य अद्य प्राप्नुयात् स्वदेशम्। संयुक्तारबामीराततः इटली देशं यावत् हस्ताक्षरितैः सहमतिपत्रैः विकासाय सम्मिलेत् नवीनागतिः। ऊर्जा सुरक्षा रक्षा सहयोग वाणिज्यपराणां क्षेत्राणां सहयोगार्थं सम्मिलेत् नवं बलम्। भारत इटली देशयोः मिथः रक्षा कृषि शिक्षा संस्कृति पारंपरिक चिकित्सा क्षेत्रेभ्यः महत्वपूर्णानि हस्ताक्षराणि। द्विपक्षस्तरीय वाणिज्यं नवविंशत्यधिक-द्विसहस्रतमवर्षं यावत् 20 बिलियन यूरो मितं यावत् भवेत् इत्यस्ति लक्ष्यम्। पश्चिम बंगाल राज्यस्य फाल्टा विधानसभा क्षेत्रे अद्य पुनर्मतदानम्। एतदर्थं निर्वाचनायोगेन सुरक्षा व्यवस्था अस्ति विहिता द्विगुणीकृता। ईरान संयुक्त राज्य अमेरिका देशयोः मिथः साधिते संवादक्रमे ट्रम्प इत्येतस्य ईरान देशाय तर्जना। असौ उक्तवान् परस्परसहमतिः यदि नैव भविष्यति तर्हि विधास्यते कठोरः पदक्षेपः। तावत् सहमतये प्रदत्तं गतः इतोपि अधिकसमयः। अपि च दिलीप ट्रॉफी इत्यतः भारतस्य गृहगत क्रिकेट क्रीडासत्रस्य जायेत समारम्भः। भारतीय क्रिकेट नियन्त्रण मण्डलेन सम्बद्धायोजनज्ञापनपत्रं विशिष्टं प्रकाशपथम् आनीतम्। अक्टोबर मासस्य 11 दिनाङ्कात् प्रभृति रणजी ट्रॉफी इत्येतस्याः प्रतियोगितायाः भवेत् आरम्भः। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी पञ्चदेशानां यात्रां सम्पाद्य अद्य स्वदेशं प्रत्यावर्तितः भवति। अवधातव्यमस्ति यत् एतस्मिन् ऐतिहासिकयात्राक्रमे प्रधानमन्त्रिणा अनेकोपलब्धयः समर्जिताः। यूएई इत्यतः इटली देशं यावत् अनेकसहमतिज्ञापनादिपत्रेषु हस्ताक्षरणादिभिः सह विकासाय विशेषगतिः सम्प्राप्ता भवेत् इति सर्वतः सबलं समाकल्यमानमस्ति। प्रधानमन्त्री नरेन्द्र मोदी स्वीये इटली देशस्य यात्राक्रमे खाद्य कृषि संघटनस्य मुख्यालयस्य अपि भ्रमणम् अकरोत्। एतस्मिन् अवसरे प्रधानमन्त्री नरेन्द्र मोदी एग्रिकोला मेडल इत्याख्येन पुरस्कारेण अपि सम्मानितः अभवत्। तत्र प्रधानमन्त्री अवदत् यत् भारताय खाद्यसुरक्षा वस्तुतः मानवतां प्रति कर्तव्यमात्रमस्ति इति। भारते सस्योत्पादनं पृथिवी मातरं प्रति गहनसम्बन्धं प्रदर्शयति इत्यपि तेन विशेषतः उक्तम्। प्रधानमन्त्री अनुसारेण एतदर्थं पुरस्कारः एषः देशस्य अन्नदातृभ्यः समर्पितः अस्ति इति। यह केवल मेरा सम्मान नहीं है, यह भारत के करोड़ों किसानों, पशुपालकों, मत्स्य पालकों, कृषि वैज्ञानिकों और हमारे श्रमिकों का सम्मान है। यह भारत की उस अटूट प्रतिबद्धता का भी सम्मान है जिसके केंद्र में मानव कल्याण, खाद्य सुरक्षा और सस्टेनेबल डेवलपमेंट है। मैं इस मेडल को अत्यंत विनम्रता के साथ स्वीकार करते हुए भारत के अन्नदाताओं को यह मेडल समर्पित करता हूं। प्रधानमन्त्री नरेन्द्र मोदी इटली यात्राक्रमे स्वके तत्र प्रधानमन्त्रिपदासीनां जॉर्जिया मेलोनी इत्येतां सम्मिल्य प्रतिनिधिमण्डलस्तरीयं संवादं साधितवान्। नेतृद्वयेन वाणिज्य निवेश रक्षा विज्ञान प्रविध्यन्तरिक्ष शिक्षा कृत्रिमबुद्धिमत्तादिकं समेत्य अन्येषु क्षेत्रेषु सहयोग संवर्धनाय सहमतिः ख्यापिता। प्रधानमन्त्री मोदी इटली देशस्य राष्ट्रपतिं सर्जियो मट्टरेला इत्येतं सम्मिल्य द्विपक्षस्तरीय सम्बन्धान् अथ वैश्विकप्रकरणानि च आश्रित्य चर्चामपि विहितवान्। देशद्वयमध्ये तावत् रक्षा कृषि शिक्षा संस्कृति पारंपरिक चिकित्सा सहितेषु अनेक महत्वपूर्ण सहमतिपत्रादिषु
हस्ताक्षरणाधिकं संवृत्तम्। रक्षामंत्री राजनाथ सिंहः भारत दक्षिण कोरिया देशयोः मध्ये संजाते रक्षोद्योग वाणिज्य विषययुते विशिष्टे हि उपवेशने सम्मिलितः अभवत्। एतस्य उपवेशनस्य उद्देश्यम् उभयोः देशयोः मिथः रक्षानिर्माणक्षेत्रस्य संवर्धनम् इति। दक्षिण कोरिया देशस्य राजधान्यां नाम सियोल नगर्याम् आयोजिते एतस्मिन् उच्चस्तरीय सम्मेलने भारत दक्षिण कोरिया देशयोः रक्षामन्त्रालयीयाः वरिष्ठाधिकारिणः अथ प्रमुखोद्योगपतयः अपि भागं गृहीतवन्तः। उपवेशने उभौ देशौ कृत्रिमबुद्धिमत्तायां नौसैन्यगतप्रविधौ च संयुक्तानुसन्धानस्य अथ संयुक्तविकासस्य सम्भावनासु अपि विस्तारपूर्वकं चर्चां साधितवन्तौ। तदनु रक्षामन्त्री राजनाथसिंहः सियोल नगर्याम् एव भारतीयसमुदायस्य जनान् समबोधयत्। अद्य पश्चिमबंगाल राज्यस्य फाल्टा विधानसभा क्षेत्रे पुनर्मतदानं भवेत्। मतदानम् अद्य प्रातः 7 वादनात् समारब्धं भवेत्। सायं 6 वादनं यावच्च प्रचलेत्। पुनर्मतदानस्य एतस्य परिणामः मे मासस्य 24 दिनाङ्के प्रकाशितः भविष्यति इति अवधातव्यम्। केन्द्रीय स्वास्थ्य मंत्री जेपी नड्डा इत्यसौ स्विट्जरलैंड देशस्य जेनेवा नगरे 79तमीं विश्वस्वास्थ्यसभां सम्बोधयन् भारतस्य सार्वभौमिकलक्ष्यान्वितस्य प्रविधिगतस्य स्वास्थ्यनवाचारस्य अथ वैश्विकस्वास्थ्यविषयस्य सर्वतः ऐक्यभावं प्रति अक्षुण्णप्रतिबद्धतां पुनरामृडितवान्। नड्डा इत्यसौ अग्रे उक्तवान् यत् सम्पूर्णप्रशासन सम्पूर्णसमाजयोः दृष्टिकोणस्य अन्तर्गतं भारतं सर्वेभ्यः अल्पशुल्कयुतं सुलभम् अथ गुणवत्तापूर्णं च स्वास्थ्यसौविध्यं प्रापयितुं सततम् अग्रे प्रवर्धमानमस्ति इति। India is accelerating towards universal health coverage by expanding access to quality and affordable health care. For this, we have established 185,000 health and wellness centers, namely Ayushman Arogya Mandirs. In addition, we are committed to developing a robust and resilient public health infrastructure for pandemic preparedness and emergency responses. Complementing this, the Ayushman Bharat Digital Mission is strengthening India's national digital health ecosystem by creating over 880 million unique digital health identities which facilitate longitudinal health records and seamless continuum of care. संयुक्त राज्य अमेरिका देशस्य विदेशमन्त्री मार्को रूबियो इत्यसौ 4 दिवसीय यात्रार्थं भारतम् आयातुं सिद्धः। असौ शनिवासरे भारतम् आगच्छेत् अथ मे मासस्य 23 दिनाङ्कतः 26 दिनाङ्कं यावत् देशस्य विविधराज्यानां भ्रमणमपि कुर्यात्। वस्तुतः रूबियो इत्येतस्य एषा प्रथमा भारतयात्रा भवेत्। तावदसौ ऊर्जा सुरक्षा वाणिज्य रक्षा सहयोगादिषु विषयेषु मुख्यरूपेण चर्चां कुर्यात्। प्राप्तसूचनानुसारं मार्को रूबियो इत्यसौ भारतयात्रावधौ कोलकाता, आगरा, जयपुर, दिल्ली इत्येतानि नगराणि प्रति गच्छेत्। रूबियो इत्यसौ नवदिल्ल्यां भारतीयनेतृभिः साकं द्विपक्षस्तरीयोपवेशनेन समं क्वाड इत्येतस्य समूहस्य विदेशमन्त्रिणाम् उपवेशने अपि सम्मिलितः भवेत्। तस्मिन् समायोक्ष्यमाणे उपवेशने भारत, संयुक्त राज्य अमेरिका, जापान, ऑस्ट्रेलिया इत्येतेषां देशानां विदेशमन्त्रिणः अपि तत्र सम्मिलिताः भवेयुः इति सूच्यते। एकं राष्ट्रम् एकं निर्वाचनम् इत्याख्ये प्रस्तावे विमर्शं कुर्वत्याः संयुक्तसंसदीयसमित्याः अध्यक्षः पी चौधरी इत्यसौ निरूपितवान् यत् लोकसभा विधानसभयोः निर्वाचनं यदि एकस्मिन्नेव समये जायेत तर्हि देशाय 7 लक्षकोटिरूप्यकाणां लाभः भवेत् इति। अथ तस्य सञ्चितराशेः उपयोगः विकासकार्येभ्यः विधातुं शक्येत। असौ प्रबलतया कथितवान् यत् तेन हि धनराशिसञ्चयेन देशस्य सकलगृह्योत्पादे 6.1% यावत् वृद्धिः जायेत। अवधातव्यमस्ति यत् एषा समितिः गुजरातराज्यस्य 3 दिवसीय यात्राक्रमे अस्ति। तावत् पी चौधरी इत्यसौ इतोपि स्पष्टं विहितवान् यत् देशस्य 6 पूर्वमुख्यन्यायाधीशैः अपि एष प्रस्तावः पूर्णतः वैधः समुद्घोषितः अस्ति इति।
नाइजीरिया देशस्य नेशनल इंस्टीट्यूट फॉर पॉलिसी एंड स्ट्रेटेजिक स्टडीज इत्याख्य संस्थानसम्बद्धम् एकविंशतिसदस्यसमन्वितं प्रतिनिधिमण्डलं भारतप्रवासावधौ नवदिल्लीस्थितायाः प्रसारभारत्याः भ्रमणं सद्यः एव सम्पादितवत्। एतस्मिन् क्रमे रचनात्मकार्थव्यवस्था अथ नाइजीरिया देशे सततविकासः, समाह्वानानि, सम्भावनाः, अवसराः च इत्येतद्विषये विशिष्टा चर्चा समभवत्। तावत् सञ्जाते संवादसत्रे हि एतस्मिन् प्रसारभारत्याः वरिष्ठाधिकारिणः लोकतान्त्रिकमूल्यानि प्रबलीकर्तुम् अथ सांस्कृतिकादानप्रदानं संवर्धयितुं च अन्ताराष्ट्रियसहयोगे सार्वजनिकप्रसारणस्य भूमिकां प्रकाशितवन्तः। प्रतिनिधिमण्डलाय एतस्मै प्रसारभारत्याः सुविस्तृतप्रसारप्रविधिसम्बद्धस्य ज्ञानस्य अथ वार्तोत्पादनप्रणाल्याः च विषययोः विशदय्य सूचना प्रदत्तं गता। भ्रमणावधौ प्रतिनिधिमण्डलेन एतेन डीडी न्यूज इत्येतस्याः वाहिन्याः नियन्त्रणकक्षस्य अथ वार्ताकक्षस्य अपि निभालनं विहितम्। अथ भारतस्य प्रसारणव्यवस्थाविषये गहनावगमनम् आप्तम्। India and Nigeria enjoy strong and friendly relations built on mutual respect, cooperation, and shared democratic values. Exchanges such as this study tour play an important role in strengthening institutional understanding and enhancing people-to-people connection between our two countries. Prasar Bharati, as India's public service broadcaster, serves millions of viewers and listeners across the country through television, radio, and digital platforms. Our mission is to provide credible information, promote education and awareness, and reflect the rich cultural diversity of India. ईरान संयुक्तराज्य अमेरिका देशयोः मिथः साधिते संवादक्रमे ट्रम्प इत्येतस्य ईरान देशमालक्ष्य तर्जना प्रकाशपथं समायाता अस्ति। तावदसौ उक्तवान् यत् परस्परसहमतिः यदि नैव भविष्यति तर्हि कठोरः पदक्षेपः विधास्यते इति। तावत् एतस्यै सहमत्यै इतोपि अधिकसमयः प्रदत्तं गतः अस्ति इति अवधातव्य तथ्यम्। दलीप ट्रॉफी इत्यतः भारतस्य गृहगत क्रिकेट क्रीडासत्रस्य समारम्भः जायेत। तावत् भारतीय क्रिकेट नियन्त्रणमण्डलेन सम्बद्धा योजनज्ञापनपत्रं विशिष्टं प्रकाशपथमानीतमस्ति। अक्टोबर् मासस्य 11 दिनाङ्कात् प्रभृति रणजी ट्रॉफी इत्येतस्याः प्रतियोगितायाः अपि समारम्भः भवेत् इत्यपि क्रीडाप्रेमिभिः विशेषतः ध्यातव्यम्। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।